अस्तु यथाक्रमं वयं प्रार्थनाश्लोकैः आरभामहे। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अस्तु, सर्वेषाम् अस्मिन् वर्गे स्वागतम्। अद्य वयम् अभ्यासम् एव कुर्मः। अद्य वयं किं कुर्मः? कथापठनम् अनुवर्तयामः, अग्रे नयामः। कथापठनं नाम किरातार्जुनीयम् इति तस्याः कथायाः प्रथमं भागं वयं गतकक्षायां पठितवन्तः। इदानीं तस्य अग्रिमं भागं पठामः। अस्तु, एकनिमिषम्, अहं मम दृश्यं संविभाजयामि। अस्तु, सर्वे द्रष्टुं शक्नुवन्ति किल? आम्। अस्तु, अत्र गतकक्षायां वयं पठितवन्तः। कोऽपि स्मरति वा प्रथमे भागे किं सम्भवम्? कुत्र अस्ति महोदय? किं किरातार्जुनीयम् इति षष्ठे अध्याये 107 in the book. कोऽपि स्मरति वा किं सम्भूतम् अस्मिन् भागे? यदा धृतराष्ट्रः वनं गच्छति, अग्रजाः अग्रजैः सह सः इष्टवान् दुर्योधनं कथं राजपरिपालनं करोति इति। सः एकः किरातम् आह्वय तं इन्द्रप्रस्थं प्रेषयति। ब्रह्मचारिवेषं धृत्वा सः तत्र गच्छति, प्रत्यागच्छति, युधिष्ठिरं वदति। दुर्योधनः सम्यक् राज्यपरिपालनं करोति, सेवकान् मित्रैः इव परिपालयति। अनन्तरं मित्राणि बन्धूनिव दृश्यति। प्रत्येकं वाक्यम् इति न अपेक्षते, स्थूलतया आपाततः किं प्राचलत् इत्येव। वदति, सः द्यूतः वदति, अस्तु सः सम्यक् राज्यपालनं करोति इति। अनन्तरं किम् अभवत्? किरातः पारितोषिकं दत्त्वा प्रेषयति। तस्य अग्रजैः सह सम्भाषणं
करोति वदति किं किरातम् उक्तवान् इति। तथा द्रौपदी वदति भवान् पत्नी अपि परित्यज्य वनम् आगच्छति। भीमः बहु कष्टम् अनुभवति। अर्जुनः अपि कष्टम् अनुभवति। सकलदेव अपि कष्टम् अनुभवन्तौ। तदा साधु गुणं परित्यज्य युद्धं करोतु अस्तु, उत्तमं, बहु सम्यक् महोदय। अस्तु, करताडनं कुर्मः। वेङ्कटरमण महोदय बहु सम्यक्तया उक्तवान्। अस्तु, एवम् अतः द्रौपदी वदति, अस्तु एवम् अभवत्, इदानीं भवान् तूष्णीं मा तिष्ठ, त्वं तूष्णीं मा तिष्ठ, युद्धाय सज्जीकुरु इति सः इति द्रौपदी वदति। अस्तु, तदनन्तरम् अपि वयं पठितवन्तः किल, अथवा न वा? न, अग्रिमं भागं वयं न पठितवन्तः। अस्तु, इदानीं वयम् अस्तु, उत्तमम्, इदानीं वयं पठिष्यामः तदनन्तरं किं प्रचलति इति। वयं किं कुर्मः, अत्र सन्धिविभजनं कृत्वा एव पठिष्यामः। यः पठति, यः वा अथवा या पठति, सः अथवा सा कृपया सन्धिविभजनं कृत्वा एव पठतु। अनन्तरं यत्र कुत्रापि कस्यापि प्रश्नः अस्ति, कृपया तत्र कक्षां स्थगयित्वा पृच्छन्तु। अपरिचिताः शब्दाः सन्ति अथवा किमपि न अवगच्छन्ति चेत् कृपया स्थगयित्वा प्रश्नं पृच्छन्तु। नो चेत् सुलभवाक्यानि अपि सन्ति, तेषां अर्थः सम्यक् अवगम्यते चेत् अग्रे वयं झटिति गच्छामः। यतः कथा तु प्रायः दीर्घा, बहु दीर्घा अस्ति। अस्तु, उत्तमं। क्षम्यतां महोदय, तत्र अल्प सन्देहः अस्ति। तत्र द्वितीय पङ्क्तिं वाक्यः अस्ति, तथापि मम हृदयव्यक्ता वक्तुं मां प्रेरयति। तत्र उत्तमपुरुष प्रथमपुरुष क्रियापदमस्ति, कर्तृपदं नास्ति वा तत्र? प्रेरयति, ओ कर्तृपदम् इति हृदयव्यथा, क्षम्यतां, हृदयव्यथा मां प्रेरयति। हृदयव्यथा नाम किं, तस्य कः अर्थः? हृदयस्य सत्यं, एवं पेन्, डिस्ट्रेस्, हृदयस्य व्यथा, वेदना मां वक्तुं प्रेरयति। My grieving heart prompts me to say these things. अवगतं वा? अस्तु, इदानीं निजन्त शब्दः वा? न, प्रेरयति इति प्रायः औपदेशिक धातुः एव। एकनिमिषं, प्रेरयति, अस्तु, अत्र प्रेरणा
धातु एवं ईर् इति धातुः प्र उपसर्गसहितः प्रेरयति अत्र अस्तु ईरयति इत्येव रूपमेव ईरयति इत्येव अतः प्रेरयति इति तथा भवति न तु निजन्तरूपम् दशमगणः अस्ति वा अत्र दशमगणे नास्ति अत्र अदादिः इति द्वितीये गणे एव अस्ति परन्तु आम् कदाचित् एवं रूपाणि भवन्ति company here means company is this कंपने टु शेक् प्र उपसर्गे इन्स्पयर् तथा अथवा कमाण्ड् आर्डरिङ्ग् अत्र निच् इति उच्यते किल तर्हि कुत्र निजन्ते अस्तु तर्हि निजन्तरूपमेव यत् सूर्यमहोदय यत् भवती वदति तत् सम्यक् एव तर्हि कथं भवति ईरयति अत्र अस्तु अत्र सामान्य ईर्ते इति अस्तु ईर्ते इत्युक्ते स्वयं कम्पते इति अर्थः निजन्ते तु ईरयति इत्युक्ते अन्यं कम्पयति it makes making someone else tremble shake tata prerayati ityukte making someone do something athava inspiring astu aham etad na drishtavan bahu samyak dhanyavadah ahamapi na ज्ञातवान् एवं धन्यवादः अस्तु इतोपि प्रश्नाः सन्ति वा कस्यापि इदानीं कः वा का पठति सूर्या महोदय भवती एव प्रारम्भं करोतु द्वितीयं भागं पठतु अस्तु महोदय द्रौपद्या तत् पङ्क्ति वा भीमयुधिष्ठिरयोः संवादः अर्जुनस्य इन्द्रकीलप्रयाणम् द्रौपद्या वनचारणानन्तरं भीमसेनो द्रौपद्या महोदय वचनानन्तरं भीमसेनः सन्धिविभजनं कर्तुं कृपया आम् सन्धिविभजनं कृत्वा कृपया पठतु भीमसेनः वक्तुम् आरम्भं कृतवान् सः तस्य वचनं श्रेष्ठम् इति चिन्तितवान् भीमः कथयति अग्रज द्रौपद्या वचनं रमणीयं बहु बृहस्पति रप्येवं वक्तुं न शक्तः तस्य वचनं बृहस्पतिरप्येवम् इति विभज्य कृपया पठतु विभजनं कृत्वा बृहस्पतिः अपि एवं वक्तुं न शक्तः तस्य वचनम् अर्थगर्भितम् अतः तस्याः वचनं स्वीकरो तव बुद्धिः विद्यासु परिणता कथं कौरवाणां विषये सा नष्टा देवा तव बुद्धिः विद्यासु परिणता परिणता अत्र ट्रेन्ड् इति उच्यते
परिणयति इत्युक्ते डायरेक्टिंग तथा विद्यासु परिणता एवं इज ट्रेन्ड इन विद्या तथा किमपि कथं कौरवाणां विषये सा नष्टा देवाः अपि पूर्वम् अस्माकं पौरुषम् अभिनन्दन्ति स्म इदानीं ते अपहास्यं कुर्वन्ति पौरुषं प्रधानं न दैन्यं त्वं 12 वर्षाणां अवधि तत्र सन्धि वदि निरीक्षणं वर्षाणाम् अवधि निरीक्षणं वर्षाणाम् अवधि निरीक्षणं करोषि तद् व्यर्थं सम्पतः अनुभूय कः वा प्रति अर्पयति अथवा यदि स्वीकुर्मः तत् अपमानम् अस्माकम् अतः शान्तिमार्गं परित्यज्य वीरमार्गम् आश्रय युद्धं कुर्मः शत्रूणां नाशः भवतु इति नाशः भवतु इति भीमस्य वचनं श्रुत्वा युधिष्ठिरः उपदेशम् आरब्धवान् तव वचनम् अर्थपूर्वं तथापि अहं किञ्चित् चिन्तयामि सर्वं कार्यं त्वरया न कर्तव्यम् अस्तु एकनिमिषम् अत्र स्थगयामः एतावत् पर्यन्तं प्रश्नाः सन्ति वा इन्द्रकील इति एकं स्थलम् इति चिन्तयामि इन्द्रकीलपर्वते अपि अर्जुनः तस्य शस्त्राणि तत्र एव लभ्यते शिवस्य अस्त्राणि तत्रैव स्वीकृतवान् तत्रैव लभ्यते आम् आम् सत्यम् इन्द्रकील इति एकस्य स्थलस्य नाम पर्वतस्य वा किमपि स्थलस्य नाम अस्तु अत्र प्रश्नः वा महोदय बुद्धिर्विद्यासु परिणता इति अर्थः कः अत्र भीमः वदति द्रौपद्याः वचनं सम्यक् एव अस्ति अर्थगर्भितम् अस्ति अतः तस्याः वचनं स्वीकुरु तव बुद्धिः विद्यासु परिणता कथं कौरवाणां विषये सा नष्टा इति यु आर् इत्युक्ते यु आर् इंटेलिजेंट इति अहं चिन्तयामि तव बुद्धिः विद्यासु परिणता इत्युक्ते ट्रेन्ड इति अत्र उच्यते विद्यासु परिणता यु आर् ट्रेन्ड वस्तुतः प्राचीने काले अत्र शब्दद्वयम् अस्ति ज्ञानम् एकः शब्दः विद्या इति अपरः शब्दः इदानीन्तनकाले प्रायः वयम् एतौ पर्यायशब्दौ इति वदामः विद्या नाम नालेज् ज्ञानम् इत्यपि नालेज् इति चिन्तयामः परन्तु वस्तुतः प्राचीनेषु कालेषु विद्या इत्यस्य
अपरः अन्यः अर्थः आसीत् विद्या इत्युक्ते न तु ज्ञानं परन्तु निपुणता इत्युक्ते स्किल् इन् सम्थिङ्ग् एक्स्पर्टीस् इन् सम्थिङ्ग् इति अतः एव इदानीं वयं वदामः धनुर्विद्या इति तत्र उच्यते धनुर्विद्या विद्यायाः ज्ञानम् इति वदामः इत्युक्ते the knowledge of the skill of archery तथा किमपि अर्थः अत्र तु विद्यासु परिणता इत्युक्ते विद्यासु you are skilled in you are trained in many skills इति अर्थः एवम् अस्मिन् सन्दर्भे अर्थः you are trained in several topics तथापि वक्तुं शक्नुमः अस्तु See, as an administrator, as a king, as an archer, in so many these things, you are well versed and well proficient. Satyam. Well informed because of all her skills, right? And she's well informed, I guess. So, katam Kauravanam Vishiye Sanashta न परिणता त्वम् इत्युक्ते युधिष्ठिरः बुद्धिः परिणता तस्य बुद्धिः परिणता तव बुद्धिः स्त्रीलिङ्गं बुद्धिः स्त्रीलिङ्गं तदेव नष्टा इति तत्र दत्तं बुद्धिः परिणता बुद्धिः नष्टा I see. Okay. How did you lose your... Kauravanam Vishiye Sanashta. So he's telling him, how you know so many things and your buddhi is trained. How come you made this mistake in... Yeah, how come you have got... Kauravanam Vishiye? You have lost your... How was she lost? How was the buddhi lost? How was the buddhi lost in Kauravas Vishiye? In Kauravas Vishiye. Okay. सत्यं नष्टा बुद्धि नष्टा नष्टा वस्तुतः क्त प्रत्ययान्तरूपमेव नश् प्लस् क्त नष्ट इति तस्य स्त्रीलिङ्गरूपं नष्टा अस्तु इतोपि प्रश्नः वा द्वादशवर्षाणां पौरुषम् इत्युक्ते मैन्लीनेस् तथा किमपि पौरुषं प्रधानं भीमः वदति भीमः तस्य पौरुषमेव तस्य प्रधानम् इति दीनस्य भावं सत्यम् इत्युक्ते being meek meek deenah meekness you have to be manly and valorous and you should not be meek and subjugate yourself to them astu deenasya bhavah dainyam don't be mercy on them no tata nasti na dainyam you don't he should not be pitiful is what don't be meek don't be a weakling don't be meek right a weakling okay you have to show your valor you have to show your manliness you should not be weak or meek timid frightened evam atra timid frightened meek is the okay satyam deena janaya vittam there also it comes you know deyam deena janaya cha vittam bhajagovindam उत्तमम् अस्तु तदनन्तरं 12 वर्षाणाम् अवधि नाम किम् time time because they were given अवधि वस्तुतः लिमिट् तथा बाउंडरी लिमिट् तथा वस्तुतः अहं
अन्यां कक्षामपि अहं पाठयामि तत्र परिचयस्तरः एव बिगिनिंग लेवल तत्र पंचमी विभक्तिं वयं पठितवन्तः तत्र पुस्तके एकः शब्दः प्रयुक्तः आसीत् पंचमी विभक्तिः कुत्र कुत्र उपयुज्यते इत्यस्मिन् विषये तत्र उच्यते यः यत्र विभागः अस्ति तत्र अवधिभूतस्य पंचमी भवति इति एवम् अत्र अवधिभूतः इत्युक्ते अवधि नाम लिमिट अथवा पीरियड अथवा बाउंड्री अवधिभूतः इत्युक्ते यस्य अवधिः अस्ति इति चिन्तयितुं शक्नुमः the something that has a boundary so yatra vibhagah asti wherever there is a split wherever there's a split between two objects the object that has a boundary takes panchami vibhaktihi iti tatra tanim vrikshat phalam patati अत्र अवधिभूतं वस्तु अस्ति वृक्षः न तु फलं the vriksha defines the boundary of itself it is the one that has a boundary phalam tasmat patati the phalam avadhi katam avadhehe bahihi gacchati it goes outside the boundary of the tree so it becomes separate from the tree vibhagah bhavati atah yasya avadhihi asti tasya panchami bhavati iti avadhi nama boundary or limit or period etadeva apadana kriya iti uchyate astu just ama smaranam tatra gatam parantu avadhi nama boundary or limit or period तथा 12 वर्षाणाम् अवधि निरीक्षणं करोषि you are going to keep waiting or examining for 12 years तत् व्यर्थम् एवं they have given us deadline avadhi सत्य a period of 12 years तथा अस्तु सम्पदः अनुभूय को वा सम्पदः अनुभूय सम्पत् इति शब्दः तस्य द्वितीया विभक्तिः सम्पदः प्रथमा विभक्ति षष्ठी महोदय षष्ठी अपि परन्तु द्वितीया बहुवचनमपि किल अत्र अस्मिन् सन्दर्भे बहुवचनमपि द्वितीया बहुवचनं सम्पत् सम्पदः सम्पत् सम्पदौ सम्पदः इति सम्पदं सम्पदौ सम्पदः एवम् अस्तु तद् अनुभूय आगतम् अनुभूय सत्यम् अतः द्वितीय सम्पदः अनुभूय अस्तु एतत् सर्वं वयं जानीमः भीमस्य वचनं श्रुत्वा युधिष्ठिरः उपदेशम् आरब्धवान् युधिष्ठिरः वक्तुम् आरब्धवान् यत् भवान् वदति तत् सम्यक् एव तथापि किञ्चित् चिन्तयामि कार्यं त्वरया न कर्तव्यं सहसा विदधीत न क्रिया इति त्वरया इत्युक्ते किं कः अर्थः quick decision hastily in a hurriedly satyam astu there are many words that mean approximately the same parantu
अत्र त्वरया इत्युक्ते हेस्टिलि हरिड्लि झटिति इत्युक्ते त्वरयति इति सत्यं त्वरा सत्यं तत्र doing something quickly and doing something hastily अथवा hurriedly तत्र आङ्ग्लभाषायामपि कश्चित् भेदः अस्ति they are not the same अतः क्षिप्रेण झटिति शीघ्रम् एतत् सर्वं क्विक्लि इत्यस्मिन् अर्थे उपयुज्यते त्वरा इत्युक्ते हरि हेस्ट they are almost the same meaning but there is a difference त्वरया न कर्तव्यम् अस्तु विमर्शः आवश्यकः अस्तु भाग्य महोदय भवती एव पठतु विमर्शः आवश्यकः इन्द्रियाणां निग्रहः अवश्यं कर्तव्यः शान्तिः प्रधानं साधनं दुष्टाः तत्काले सुखम् अनुभवन्ति अन्ते विनश्यन्ति इति अस्तु तस्मिन् एव समये आश्रमं व्यासमुनिः आगतवान् युधिष्ठिरः अतीव सन्तुष्टः पूजासत्कारं कृतवान् अनन्तरं धर्मराजः वक्तुम् आरब्धवान् मुनिश्रेष्ठ तव आगमनेन अस्माकं जन्म सफलं त्वं निस्पृहः अस्माकं समीपे किं वा पृच्छसि अतः तवागमनम् अप्रयोजनं न पृष्टवान् अहम् अतः तव आगमन प्रयोजनम् oh sorry I was wondering that doesn't make sense अतः तव आगमन प्रयोजनं न पृष्टवान् अहम् तथापि तव वचनं श्रोतुम् इच्छामि इति उत्तमं सुलभमेव परिचयः सुलभः इति मन्ये प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु अग्रे गच्छामः अस्तु कः पठितुम् इच्छति शारदा महोदय कृपया भवती पठतु युधिष्ठिरः वचनं श्रुत्वा यार्थं व्यासमहर्षि उक्तवान् राजश्रेष्ठः त्वं सर्वेषु समानां प्रीति निक्षिप्तवान् तव स्वभावः अभिनन्दनीयः मुनिषु अपि तवायं स्वभावः स्तुतियोग्यः तव गुणैः अहं सन्तुष्टः वयं मोक्षं प्राप्तुं प्रयत्नं कुर्मः कस्मिन् अपि विशेषप्रीतिः अस्माकं नास्ति तथापि साधुजनेषु विशेषप्रीतिः भवति एव अतः उपदेशवचनानि कथयामि दुर्योधनः शस्त्रसङ्ग्रहं कृतवान् शस्त्रसङ्ग्रहं कृतवान् भवत्सु अपि शूरः अर्जुनः शस्त्रसङ्ग्रहं करोतु सः पशुपति उद्दिश्य तव कृत्वा पाशुपतास्त्रं सम्पादयतु
अहमेकं मन्त्रम् उपदिशामि तेन मन्त्रेण तपः आचरितुं शक्यते प्रथमं तपसा इन्द्रः आराधनीयः इन्द्रः इन्द्रस्य अनुग्रहेण पराक्रमः भवति अहमेकं पक्षं प्रेक्ष्यामि यक्षं प्रेक्ष्यामि सः अर्जुनं तपोवनं नयति एवमुक्त्वा व्यासः अदृश्यः जातः यक्षः आगतः अर्जुनः गमनार्थं सिद्धः तदा द्रौपदी कथयति फलपर्यन्तं तपस्याम् आचर शत्रूणां जयार्थं सामर्थ्यं सम्पादनीयं व्यासवचन अनुसर व्यासवचनम् अनुचर अस्माकं मनोरथः सफलः भवतु इति अर्जुनः दुर्योधनादीन् शत्रून् मृतवान् सः कवचं धृतवान् आकाशो पुष्पवृष्टिः अभवत् आकाशे पुष्पवृष्टिः अभवत् अस्तु एतावत् पर्यन्तं स्पष्टं वा प्रश्नः अस्ति वा अत्र अस्तु Can we go through it slowly, Mahoday? One sentence. अस्तु अहं किञ्चित् विवरणं करोमि अस्तु तस्मिन् अस्तु इदानीं भीमः किमपि अवदत् युधिष्ठिरः तस्य वचनं श्रुत्वा किमपि वदति सः वदति अस्तु झटिति कार्यम् अस्तु त्वरया कार्यं न कर्तव्यम् इति वयं शान्तिः एव प्रधानम् इति युधिष्ठिरः चिन्तयति तस्मिन् समये व्यासमुनिः आगच्छति युधिष्ठिरः सन्तुष्टः पूजां कृतवान् युधिष्ठिरः वदति मुनिश्रेष्ठ तव आगमनेन अस्माकम् अस्तु एतत् सर्वं त्वं निस्पृहः स्पृहयति इत्युक्ते डिसैर् और् लस्ट् और् तादृश प्रयोगः निस्पृहः यु आर् वितौट् एनी डिसैर् इति अर्थः स्पृह् इति धातुः निस्पृहः एवम् अस्माकं समीपे अस्तु त्वम् अतः किमर्थम् आगतवान् इति तव वचनं श्रोतुम् इच्छामि इति अस्माकं समीपे किं वा पृच्छसि निस्पृहः त्वं निस्पृहः अतः there is nothing for us to give you. There is nothing. अस्मत् त्वं किमपि न इच्छसि you don't desire anything, so there is nothing you can ask us. Even then, whatever you have to say, we will hear iti. युधिष्ठिरस्य वचनं श्रुत्वा व्यासमुनिः उक्तवान् राजवर्य त्वं सर्वेषु तव आगमन प्रयोजनं न पृष्टवान् अहम् आगमन कारणम् इति मन्ये कारणं almost same meaning, so I am not asking you why you have come. Okay तथापि वचनं श्रोतुम् इच्छामि इति युधिष्ठिरस्य वचनं श्रुत्वा व्यासमहर्षिः उक्तवान् राजश्रेष्ठ त्वं सर्वेषु समानां प्रीतिं निक्षिप्तवान् you bestow equal प्रीति on everyone
तव स्वभावः अभिनन्दनीयः मुनिषु अपि तव अयं स्वभावः स्तुतियोग्यः even in munis this kind of swabhavaha, that is equal preeti to everyone, is to be celebrated, is to be worshipped. Tava gunaihi aham santushtah. Vayam moksham praptum prayatnam kurmah. Kasminnapi vishesha preetihi. Moksham praptum prayatnam. Munihi munayah vayam kasminnapi vishesha preetihi asmakam nasti. We don't tatapi sadhu janeshu vishesha preetihi bhavati eva. In spite of that we have kim partiality tata kimapi vaktum shaknumah towards sadhu janaha. Ataha upadesha vachanani kathayami. Special attachment. Special attachment. Satya. Duryodhanaha shastra astra sangraham kritavan. He collected or accumulated weapons, I guess. Shastras and astras. Satyam. भवन्तः एतत् जानन्ति वा इति न जानामि, परन्तु प्रत्ययाः सन्ति. वयं आदौ कक्षायाः आदौ पठितवन्तः. तत्र संस्कृते प्रायः सर्वे शब्दाः प्रकृति प्रत्यय भावेन उत्पन्नाः भवन्ति. इत्युक्ते प्रकृतिः प्लस प्रत्ययः इक्वल्स संस्कृत शब्दः इति संस्कृत पदं. परन्तु सर्वे शब्दाः एतादृशाः न सन्ति. There are some imported words that just have to be taken like that. तथापि बहवः प्रत्ययाः सन्ति. वयं तु अस्मिन् वर्गे कृत् प्रत्ययाः इति पठितवन्तः. कृदन्त प्रत्ययाः, तत्र शत्रु प्रत्ययः, तादृशान् प्रत्ययान् वयं पठितवन्तः. परन्तु बहवः प्रत्ययाः सन्ति. वस्तुतः केचन प्रत्ययाः कुत्र उन् इति उणादि प्रत्ययाः इति ज्ञायन्ते. एकनिमिषम्. अत्र उणादिपाठः. अत्र महर्षिणा पाणिनिना रचितम् अष्टाध्यायी रचिता अष्टाध्यायी अस्ति. धातुपाठः अस्ति. अष्टाध्यायी नाम सूत्रपाठः. परन्तु इतोपि पाठाः सन्ति, सम्बद्धाः पाठाः. There are many more related pathas that go with अष्टाध्यायी. One of which is उणादि पाठः इति. उन् इत्युक्ते किमर्थम् इत्युक्ते प्रथमः उन् इति अपि एकः प्रत्ययः अस्ति. उन् इति प्रथमं सूत्रम्, अतः उणादि पाठः इति तस्य नाम अस्ति. अस्मिन् पाठे एकः प्रत्ययः आगच्छति यस्य नाम ष्ट्रन् इति. ष्ट्रन् एवं वा? सर्वधातुभ्यः ष्ट्रन्. अत्र पश्यन्ति चेत् वस्त्रम्, अस्त्रं, शस्त्रं, पात्रम्, इतोपि बहवः शब्दाः एवं जायन्ते. अत्र ष्ट्रन् प्रत्ययस्य कः अर्थः इत्युक्ते ष्ट्रन् नाम साधनं. अत्र किम् उच्यते? Astu. There's a meaning for the ष्ट्रन् pratyaya, which means instrument to achieve the action
of the verb, corresponding verb. Patram ityukte pa ityukte pibati iti artah. Pa iti dhatuh asti. Tatra for drinking, any sadhanam that you use is called a patram. Ityukte, that is the literal meaning of patram, something that you use to help in the action of drinking. Tata. Evam, there are many other examples. Shastram, astram, they are all this tran pratyaya. Now, idanim bhavantah chintayayuh katam artaha agataha iti. Shastram, shas ityukte to govern, to rule, to control. Shasanam. Satyam. Shastram ityukte a tool that you use to control or keep control over others. Evam kimapi chintayitum shaknumah. Tata shastram ityukte weapon iti idanim vayam vadamah. Tata evam tata santi. Astu. Idanim unadi patah tu bahu brihan asti. Idanim vayam tatra na gachamah. Kinchite mama manasi agatam atah aham vadami. Astu. Shastra, astra, shabdadvayam api shtran iti pratyayena eva sadhyam. Astu. Shastra, astra sangraham kritavan. Astu. Bhavatsu api shuraha arjunaha shastra sangraham karotu. Atra amongst you also iti atra dattam. Amongst you also bhavatsu api arjunaha shastra sangram karotu saha pashupatim uddishya tapah kritva pashupatastam sampadayatu. Satyam. Aham mantram upayadashami mantrena tapah acharitum shakyate pratham tapasa indraha aradhaniyah. Indra is to be pleased. Indrasya anugrahena parakramaha bhavati. Astu. Preshayami. Saha, he will take Arjuna to Tapavanam. Evamukta Vyasaha adrishyaha. Yaksha agataha Arjunaha gamanartham siddhaha. Tasmin samaye Draupadi kathayati phala paryantam tapasyam anuchara. Palat purvam tapobhangam ma kuru iti savadati. Shatrunam jayartham samartyam sampadaniyam. Vyasa vachanam anusara asmakam manoratah sapalaha bhavatu iti Draupadi vadati. Arjunaya vadati. Arjunaha duryodhanadina shatruna smritavan adina etc. Saha kavacham dritavan yakshena saha gatavan akashe pushpavrushtihi abhavat. Astu. Idanim vayam atra prayah astu itopi ekah bhagah asti patitum shaknumah va. Astu. Etam bhagam api vayam patishyamah tadanantaram kinchit aham itopi ekam abhyasam kartum ichchami atah kinchit shigram patamah. Astu. Idanim kah patitum ichchati bhavatsu. Patani va. Venkatraman Mahodaya, bhavan kripaya patatu. Kavyakata tabo anka prabalah prayatnah tabo bhanga prayatnah saratkalam sannihitah bhumir dhanyam samruddhya purnam abhavat. Pratinam
सरोवराश्च जलं निर्मलम् अभवत्। गगनतले पक्षी समूहः मधुरगानम् अकरोत्। सुगन्धमारुतः मन्दं मन्दं प्रावहत्। दिशः प्रसन्नाः। अर्जुनः इन्द्रकीलपर्वतं प्राप्तः। यक्षः उक्तवान्, अर्जुन, शस्त्रं धृत्वा तपस्य कुरु। तपसः मध्ये विघ्ना भवत्येव। विघ्नाः भवन्ति एव। विघ्नाः भवत्येव। भवन्ति तथापि भवन्ति एव। तथापि तदनन्तरं कल्याणं भविष्यति। अतः इन्द्रियचापलं परित्यज। शिवः तव संतापं परिहरतु। इन्द्रो लोकपालश्च तपस्सिद्धये सहाय भवन्तु। एवम् आशीर्वादं कृत्वा यक्षः स्वस्थानं गतः। उत्तमम् उत्तमम्, धन्यवादः महोदय। अत्र एतावत् पर्यन्तं प्रश्नाः सन्ति वा? शरत्कालसन्निहितः भूमिः धान्यसमृद्ध्या पूर्णा अभवत्। नदीनां सरोवराणां च जलं निर्मलम् अभवत्। गगनतले आकाशे, गगनम् इत्युक्ते आकाशः, पक्षिसमूहः मधुरं गीतम् अकरोत्, मधुरं गानम् अकरोत्। सुगन्धः मारुतः इत्युक्ते विण्ड्। अत्र अमरकोशे अपि आगच्छति। प्रायः भवन्तः जानन्ति। अत्र स्वर्गवर्गे मरुतस्य अपत्यं पुमान् मारुत। सत्यं। अत्र पश्यन्तु, विण्ड्, शसनस्पर्शनो वायुः मातरिश्वा सदा गतिः। पृषदश्वो गन्धवः गन्धवाः नीलाशुगाः। समीरमारुतमरुज्जगत्प्राणसमीरणाः। समीर मारुत मरुत् जगत्प्राण समीरण। एतत् सर्वं वायुः इत्यस्य शब्दस्य पर्यायशब्दाः सन्ति इति। समीरः इति अत्र समीरः, क्षम्यतां, मारुतः मन्दं प्रावहत्। दिशः प्रसन्नाः। दिशः direction. Dick, all the directions. Directions. अस्तु, अहं न अवगच्छामि। दिशः प्रसन्नाः इत्युक्ते directions were happy इति वा? कः अर्थः इति अहं न जानामि। I mean, they were beautiful because of the the whole atmosphere with the surroundings were beautiful. Surrounding were pleasing. Yeah, peaceful. अस्तु। अर्जुनः इन्द्रकीलपर्वतं प्राप्तवान्। यक्षः उक्तवान्, अर्जुनः शस्त्रं धृत्वा तपस्यां कुरु। तपसः मध्ये विघ्नाः भवन्ति एव, निश्चयेन भवन्ति एव। तथापि तदनन्तरं कल्याणं भविष्यति। अतः इन्द्रियचापलं परित्यज। चापलम्, इन्द्रियचापलं, चपलस्य भावः। चपलं means wavering. Chapalam means wavering. सत्यं, wavering. Don't let your Fickle waver. Chapalasya bhavah. fickleness, right? स्थिरभावेन। सत्यम्। इन्द्रिय इत्युक्ते
sense organs. Do not be Carried do away. not be carried away by the wandering of the sense organs. Shivaha tava santapam pariharatu. Santapam ityukte santapaha नाम किम्? अहमपि न जानामि. Tapam actually heat. तापः. Heat, burning heat. सन्तापं परिहरतु, निवारयतु. इन्द्रः लोकपालः च तपस्सिद्धये सहायाः भवन्तु. एवम् आशीर्वादं कृत्वा यक्षः स्थानं गतः. अस्तु, उत्तमम्. इदानीम् अनुराधा महोदय, भवती अग्रे पठतु. अर्जुनः इन्द्रकीलपर्वते अवसत्. पर्वतसमीपे गङ्गा नदी प्रवहति. स प्रदेशे अतीव रमणीयः आसीत्. तथा वृक्षाः भ्रमरैः आवृताः. पक्षिणः मधुरनादेन कूजन्ति. प्रायः ते अर्जुनाय यजघोषं कुर्वन्ति इव. तत्र कलहंसाः गङ्गाजले तरन्ति. तदपि दृश्यं बहु मनोहरम्. एवं रम्यं दृश्यम् अर्जुनः दृष्टवान्. पर्वतस्य परिसरः प्रशान्तः. अर्जुनः तत्र तपस्याम् आरब्धवान्. सर्वाणि इन्द्रियाणि स्वाधीनानि कृतवान्. कठिनं तपः एव आचरितवान्. तथापि तपः अनुष्ठानेन तेन खेदः न अनुभूतः. तपसः प्रभावेन तस्य शरीरम् उज्ज्वलम् अभवत्. शरीरकान्तिः सर्वत्र प्रसृता. अर्जुनस्य तपः प्रभावयुतं जातम्. तत्र वने क्रूरमृगाः अपि हिंसाकार्यं पर्यत्यजन्. वृक्षाः पल्लवैः समृद्धाः अभवन्. आकाशः अपि निर्मलः अभवत्. भूतलमपि धूलिकणरहितं जातम्. अर्जुनस्य अस्तु, धन्यवादः महोदय. एतावत् पर्यन्तं प्रश्नाः सन्ति वा? सुलभपरिच्छेदः इति चिन्तयामि, परन्तु प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु. अस्तु, तत्र इन्द्रकीलपर्वते अवसत्. गङ्गा नदी प्रवहति. सः प्रदेशः अतीव रमणीयः. वृक्षाः भ्रमरैः आवृताः. The trees were dense with the surrounded by bees. पक्षिणः कूजन्. प्रायः ते अर्जुनाय जयघोषं कुर्वन्ति इव. तत्र कलहंसाः गङ्गाजले तरन्ति. कलहंसाः इत्युक्ते swans, right? अस्तु, स्वान्स्. अस्तु, तदपि दृश्यं बहु एवं रम्यं दृश्यम् अर्जुनः दृष्टवान्. पर्वतस्य परिसरः प्रशान्तः. अर्जुनः तत्र तपस्याम् आरब्धवान्. सर्वाणि इन्द्रियाणि स्व अधीनानि कृतवान्. अधीनानि इत्युक्ते कंट्रोल. अधीनं, स्वाधीनं, पराधीनं, स्वाधीनं. He brought them under his control. कठिनं तपः एव आचरितवान्. तथापि तपोनुष्ठानेन तेन खेदः न. He did not experience any sadness or any negative feeling in spite of the katinam tapah. Tapah iti नपुंसकलिंग शब्दः कृपया स्मरन्तु. अतः द्वितीया एकवचनरूपमपि तपः एव. कठिनं तपः आचरितवान्, अर्जुनः आचरितवान्. तपसः प्रभावेन तस्य शरीरम् उज्ज्वलम् अभवत्. शरीरकान्तिः उज्ज्वलं, क्षम्यताम्, शरीरकान्ति सर्वत्र प्रसृता.
तपः प्रभावयुतं जातं प्रभावयुतम् इत्युक्ते किम् पवर्फुल् वा पवर्फुल् प्रभावं युतम् अस्तु प्रभावः नाम प्रायः इन्फ्लुएन्स् इत्येव किल प्रभावः तस्य प्रभावः means it's power अस्तु इफेक्ट् एवमेवमेव अस्तु अस्तु पवर् प्रभावयुतं filled with प्रभाव जातं तत्र वने क्रूरमृगः अपि हिंसकार्यं पर्यत्यजन् वृक्षाः पल्लवैः समृद्धाः अभवन् पल्लवैः इत्युक्ते buds of the flowers. Oh, okay. Okay. Buds. Sprouted. कालिदासस् वसन्त वर्णने एते शब्दाः आगच्छन्ति पल्लवाः पल्लवगुच्छाः उत्तमम् उत्तमम् आकाशः अपि निर्मलः अभवत् भूतलमपि ग्रौण्ड् रहितं जातं धूली इत्युक्ते किम् धूली इस् डस्ट् राइट डस्ट् धूली कण इत्युक्ते पार्टिकल्स् धूली कण रहितं जातं without goduli vela it is said, you know, when the cows come home, that is called the goduli vela rahitam रस्व अस्ति खलु महोदय धूली धूली धूलिः इति ह्रस्वैकारः सत्यम् अस्तु हेमा महोदय भवती समापयतु कृपया अर्जुनस्य तपो वैभवेन वनचराणां कष्टं जातम् आहार विहारेषु क्लेशः अनुभूतः ते सर्वे इन्द्रसमीपं गताः अर्जुनस्य तपो विचारं तस्मै निवेदितवन्तः इदं श्रुत्वा इन्द्रः हृष्टः किन्तु सः सन्तोषं न प्रकटितवान् सः अर्जुनस्य परीक्षां कर्तुम् इष्टवान् इन्द्रः अर्जुनस्य तपोभङ्गं कर्तुम् अप्सरसां सकाशे उक्तवान् कटाक्षपातैः अर्जुनस्य वशीकरणं कर्तव्यं शापभयं मा अस्तु इति अप्सरसः प्रस्थिताः ताः विविधैः भूषणैः विभूषिताः तपोविघ्नार्थं ताः उच्चैः वार्तालापं कृतवत्यः हावभावान् प्रदर्शितवत्यः किन्तु अर्जुनः न विचलितः सः जितेन्द्रियः अतस्तासां चेष्टाः विफलाः जाताः ताः स्वस्थानं प्रति निवृत्ताः अस्तु अत्र प्रश्नाः सन्ति वा अस्मिन् परिच्छेदे कटाक्षपातैः कटाक्ष इत्युक्ते किम् Aksha is corner of the eye. Corner of the eye. Here, right? Kataksham. Not Pratyaksham. Yeah, not Pratyaksham. Something. No. Kataksham is not Pratyaksham. Satyam. Tatra Corner of the eye. Corner of the eye. Looking at someone through the side of the eye. In Lakshmi Slokam it will come. Even Saundarya Lahari, Yeah. She blesses with the corner of the Blesses with the corner. Even a kite can bless. We always say, no,
Deva Kataksham, Krishnasya Kataksham, So even a sideways glance, that Sideways itself is glance. enough for us. We don't need the full yeah. drishti of us. Even that in Telugu, Kri Kanta it comes in all the songs, Telugu Yeah. songs. The corner of the eyes. उत्तमम् अस्तु परन्तु अत्र तु they are it is pataihi by the falling of the itukte let your Falling of the okay. let your eyes fall on him itukte Fall on him. तथा किमपि अत्र With the sideways glances rather, right? सत्यं Tritiya vibhakti. glance न अत्र अप्सरसः Apsarasa. इन्द्रः अप्सर He's telling them that अप्सरसः वदति try to seduce him तथा वशीकरणं कर्तव्यम् इति Indrah uktavan apsarasa. आम् आम् सत्यं सत्यं शापभयं मास्तु इति अप्सरसः प्रस्थिताः विविधभूषणैः विभूषिताः तपो विघ्नार्थं ताः उच्चैः वार्तालापं कृतवत्यः हावभावान् प्रदर्शितवत्यः कोऽपि जानाति वा हावभावान् इत्युक्ते हावभावः इत्युक्ते कथं वदामः अस्तु Animated न अत्र coquettishness flirting तथा किमपि तत्र articulated हाव love gesture amorous gesture तथा किमपि indication of a passion or purpose by look or gesture तथा हाव अस्तु हावभावः अस्तु एकनिमिषम् gesture. any coquettishness अत्र Okay. Yeah. अस्तु धातुः अस्ति hue to call अस्तु Hue bhave. hue इति धातुः अस्ति अहम् आह्वयति तथा वा आह्वयति अपि तस्मात् धातुः एव आगच्छति वा एकनिमिषम् Inviting. स्पर्धायां शब्दे च अस्तु अस्तु एवं तथा किमपि कुर्वन्तु इति किन्तु अर्जुनः न विच्छति तथा ते तत्र calculated to excite amorous sensation किमपि तथा कुर्वन्तु इति ते ताः प्रदर्शितवत्यः परन्तु अर्जुनः तपोभङ्गः न जातः सः जितेन्द्रियः नाम इन्द्रियेषु जितः he who has master of his senses. master of senses इंद्रियाः येन सह जिताः इन्द्रियाः येन उत्तमम् he who has won over his senses इति अर्थः अतः तासां चेष्टाः विफलाः जाताः ताः स्वस्थानं प्रति निवृत्ताः इति प्रतिगतवत्यः इति प्रत्यागतवत्यः एवं अत्र वयं स्थगयामः प्रस्थिताः इत्युक्ते they left, is it they started प्रस्थिताः started they set off महोदय अप्सरसाम् इति बहुवचनं षष्ठीवचनं वा अप्सरसः कुत्र अस्ति अप्सरसाम् इति अत्र अप्सरसां सकाश उक्तवान् अप्सरस् इति प्रातिपदिकां
परन्तु वस्तुतः प्रथमा एकवचनरूपमस्ति अप्सराः इति अप्सराः it's a bit confusing if you don't know ekनिमिषम् but here it is the bahuvachana Mahodaya, right? सत्यं बहुवचनरूपं बहुवचनं षष्ठी बहुवचनरूपम् अप्सरसाम् प्रथमा बहुवचनरूपम् अप्सरसः इति अप्सरसः अत्र एकनिमिषम् अत्र अहं दर्शयामि रूपाणि नामपदानि तेजस् महोदय तेजाः उत्तमं न तेजस् इति नास्ति तेजस् इति पुल्लिङ्गः शब्दः एकवचनं तेजाः तेजः एव नपुंसकलिङ्गशब्दः परन्तु अत्र ओजस् इति तेजः इति अस्ति महोदय एकवचनं अस्तु अस्तु प्रायः भवेत् परन्तु अहं जानामि ओजस् इति शब्दः ओजाः इति अस्तु प्रायः यद् भवती वदति तत् सत्यमेव अत्र दोषः अप्सरस् अप्सराः इति अप्सराः इति बहुवचनम् इति मा चिन्तयन्तु अप्सराः अप्सरसौ अप्सरसः इति बहुवचने अप्सरसः एव संबोधन अप्सरसः षष्ठी बहुवचनम् अप्सरसाम् इति लिखितमस्ति तत्र अप्सरसां षष्ठी बहुवचनं सम्यक् एवम् अत्र वयं स्थगयामः एवं अप्सरसः स्वस्थानं प्रति गताः इति प्रतिनिवृत्ताः एवं अनन्तरं किं भवति इति अग्रिमे वर्गे वयं पठिष्यामः इदानीम् अहम् एकं अन्वयरचनायाः एकम् अभ्यासं वयं कुर्मः तत्र वयं भगवद्गीतायाः प्रथमे अध्याये श्लोकान् पठितवन्तः आस्म तत्र कियत् पर्यन्तं वयं समापितवन्तः संजय उवाच एवमुक्तः ऋषिकेशः गुडाकेशेन भारत सत्यम् एकनिमिषम् अस्तु तर्हि एवं वा अत्र संजय एवमुक्तः ऋषिकेशः गुडाकेशेन एवं गुडाकेशेन उक्तः कः किम् उक्तम् अर्जुनः सेनयोः उभयोः मध्ये रथं स्थापय इति सः श्रीकृष्णाय वदति श्रीकृष्णः एवं करोति सेनयोः उभयोः मध्ये स्थापयित्वा रथोत्तमं स्थापयित्वा सः वदति उवाच पश्य पार्थ एतान् समवेतानुकुरून् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् एतान् सर्वान् पश्य इति सः वदति सः श्रीकृष्णः उवाच एतावत् पर्यन्तम् अस्माभिः समाप्तम् अनन्तरं किम् इति वयं पठिष्यामः कः पठितुमिच्छति कः वा का अस्ति यः पूर्वं न अकरोत् नरेश महोदय भवान् पठितुम् इच्छति वा आम् अहं पठामि तत्र अपश्यत् स्थितान् पार्थः पितॄनथ पितामहान् पितॄन् अथ पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा सखीन् तथा
श्वशुरान् सुहृदः च एव सेनयोः उभयोः अपि। उत्तमम् उत्तमम्। एवं तत्र अपश्यत् तत्र एवं श्रीकृष्णः वदति पार्थ पश्य एतान् समवेतान् कुरून् इति श्रीकृष्णः वदति। पार्थः पश्यति, पार्थः अपश्यत्। तत्र पार्थः अपश्यत् कान् अपश्यत्? स्थितान् पितॄन् पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् श्वशुरान् सुहृदः च उभयोः सः एतान् सर्वान् अपश्यत् इति। सुलभमेव किल? अनन्तरं किं जातम्? उत्तमं नरेश महोदय, धन्यवादः। इदानीं परमेश्वरन् महोदय भवान् पठति वा? महोदय श्रूयते वा? श्रूयते। तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परया अविष्टः विषीदन्ति अब्रवीत्। विषीदन् इदम् अब्रवीत्। विषीदन् इदम् अब्रवीत्। तस्मान् वीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परया अविष्टः विषीदन् इदम् अब्रवीत्। Then Abhishek means after seeing them, Saha Kaunte Sarvan Bandhun Avasthitan. After seeing all these relatives standing there, overcome by compassion. परमेश्वर महोदय किमपि न श्रूयते। कृपया परयाविष्टः overcome or overwhelmed. विषीदम् इदम् अब्रवीत्. He told with sorrow, sadness. सत्यं सत्यं। उत्तमम् उत्तमम्। एवं वयं अन्वयं कर्तुं शक्नुमः। तान् सर्वान् तान् बन्धून् सर्वान् अवस्थितान् तान् बन्धून् समीक्ष्य इदानीं वयं किञ्चित् अन्वयरचनायाः पद्धतिं पुनरावर्तनं कुर्मः। पद्धतिं आवर्तयामहे। अत्र प्रथममस्ति पद विभागः। सन्धिं विभज्य वयं प्रत्येकं शब्दं लिखामः इति। तत् किं पदविभागः इति? पदच्छेदः महोदय। पदच्छेदः प्रथमं सोपानम् एवं भवति। तदनन्तरं अस्तु, तदनन्तरं किं कुर्मः? प्रतिपदार्थः इति अस्तु, तदपि अग्रे कर्तुं शक्नुमः। प्रतिपदार्थं प्रत्येकं पदस्य कः अर्थः इति वयं लिखामः। अनन्तरं किं कुर्मः? अत्र क्रिया अत्र वाक्य अस्तु, तदनन्तरं प्रायः पदपरिचयः अथवा वाक्य विश्लेषणं। प्रायः अत्र किं क्रियते? what is the vibhakti vachana linga for namapada
and what is the vachana, lakara, अपि च पुरुष for क्रियापदं तथा वयं लिखामः परन्तु अस्मिन्नेव सोपाने वयम् एवं कर्तुं शक्नुमः वाक्यविभागम् इति so this is the unique step introduced by Jayakumar Mahodayah asmakam acharyah so after doing vakya vibhagah the parichaya and vakya vishleshanam can be easily done. Vakya vibhagah is essentially splitting the sentence by subclause athava or sub-sentences. Atra vayam pashyamah chete. So we have to identify the kriya padam athava kriya padam iva kimapi padam. So kriya iti vayam atra वस्तुतः क्रियापदानि साक्षात् क्रियापदानि अत्र अब्रवीत् इति एकम् अस्ति अनन्तरं अवस्थितान् समीक्षा अस्तु परन्तु समीक्षा इति it is not a साक्षात् क्रियापदम् it is a ल्यपन्तं परन्तु तथापि क्रियापदस्थानं प्राप्नोति क्रियापदस्य स्थानं प्राप्नोति because it will continue in the next shloka and then you will get the विषीदन् अस्तु विषीदन् शत्रुप्रत्यय अपि च अवस्थितान् so normally the pratyaya such as tva lyap kta tavatu astu tavatu prayah prachineshu granteshu tavantah prayogaah na santi परंतु विषीदन शत्रु शानच एवं प्रत्ययाः क्रियापदस्थानं प्राप्तुम् अर्हाः they are fit to be a replacement for kriyapada but not always they can either be the replacement for the kriyapada or technically they are always visheshanam so they can be considered as a visheshanam also. So we have to identify which one makes the more sense. Asmin sandarbhe samikshya iti pratamam vayam svikurmah. Samikshya. Let us try to connect the other words with samikshya. That particular subclass with samikshya. Idanim vayam pratama vibhaktyam, dvitiya vibhaktyam, tritiya vibhaktyam ke shabdaha santi iti vayam पश्यामः प्रथमम् अतः एवं वयं लिखामः एवं सप्तविभक्तयः सन्ति एतेषु कः अत्र समीक्ष्य इति शब्दस्य अन्विताः शब्दाः के इति वयं जानीमः प्रथमविभक्त्यां सः कौन्तेयः अस्तु अनन्तरं द्वितीयाविभक्त्यां तावदेव सर्वान् अवस्थितान् तान् बन्धून् अपि च तान् इति न तद् अग्रिमे वाक्ये आगच्छति but kriyapadam iva asti avishtaha आविष्टः सत्यम् आविष्टः सत्यम् अत्र पश्यन्तु सः कौन्तेयः सर्वान् अवस्थितान् बन्धून् समीक्ष्य इति अतः अवस्थितान् इति इदानीं
क्रियापदम् इव वयं न bhajamahe. We don't consider it as a kriyapadam. It is atra, it is a visheshanam. Aham uktavan sarvada tan kta pratyanta rupani shatri pratyanta rupani ete sarve kartri padasya अथवा kadachit karma padasya visheshanani bhavanti, and they are adjectives of the kartri or karma padam. अतः अस्मिन् सन्दर्भे अवस्थितान् इति कर्तृर्थे क्त प्रत्ययः. अतः the complete subclause for this अवस्थितान् न अवस्थितः द्वितीया सः कौन्तेयः सर्वान् अवस्थितान् बन्धून् समीक्ष्य एवं. This is an entire subclause. This subclause is finished. Atah for each subclause we have to actually do the akanksha paddhatihi. So we will start with samikshya. Anantaram kaha samikshya saha samikshya कीदृशः सः समीक्ष्य क्षम्यतां कौन्तेयः समीक्ष्य कीदृशः सः कौन्तेयः सः कौन्तेयः कान् समीक्ष्य तान् समीक्ष्य कीदृशान् तान् समीक्ष्य सर्वान् तान् तथा एकमेकं पदं तत्र योजयित्वा वाक्यं सत्यं सत्यं सम्पूर्णं वाक्यं वयं साधयामः. So that part of the shloka is over. Anantaram punaha for the next idanim avasthitan iti gatam. It is no longer considered a kriya padam like thing. Idanim abravit iti asti. Anantaram abravit iti vayam svikurmaha. Tasya sambadhitaha shabdaha ke iti vayam pashyamaha. Atra kripaya paraya avishtaha विशीदन इदम अब्रवीत इति अस्ति. वस्तुतः अब्रवीत पुनः कः अब्रवीत इत्युक्ते अस्तु सः कौन्तेयः एव. So again it repeats. सः कौन्तेयः कीदृशः सः कौन्तेयः विशीदन कौन्तेयः आविष्टः अस्तु आविष्टः वस्तुतः आविष्टः इट्स् अ सेपरेट सब क्लॉज. आविष्टः कया आविष्टः कृपया आविष्टः कृपया आविष्टः कीदृश्या कृपया आविष्टः परया कृपया आविष्टः. By great compassion, overcome by great compassion. Evam. So this is another fragment, a subclause that is complete by itself. So for each of these subclauses we will do akanksha paddhatihi separately. Ataha avishtah kaya avishtah kripaya avishtah कीदृश्या परया कृपया आविष्टः एवं अस्तु. अब्रवीत् सः कौन्तेयः विशीदन् इदम् अब्रवीत् अत्र पुनः we will start with just सत्यं प्रथमं तु कौन्तेयः कः अब्रवीत् कौन्तेयः सः कीदृशः सः कौन्तेयः अब्रवीत्. पुनः कीदृशः विशीदन् सः कौन्तेयः इदम् अब्रवीत्. by the saddened सः कौन्तेयः अब्रवीत्. किम् अब्रवीत् इदम् अब्रवीत् इति. अतः now we have three separate fragments of sentences due to three separate subclauses. Saha kaunteyah sarvan bandhun samikshya paraya kripaya avishtah vishidan
अन्ते सर्वं योजयामः अत्र सः कौन्तेयः पुनः आगच्छति अतः सर्वं योजयामः सः कौन्तेयः तान् सर्वान् अवस्थितान् बन्धून् समीक्ष्य परया कृपया आविष्टः विषीदन् इदम् अब्रवीत् एवं सर्वं योजयित्वा वयं अन्वयं प्राप्नुमः अन्तिमम् अन्वयं प्राप्नुमः एवं So in the exam, one minute, in the exam if you are given a word, you have to first do padacheda and then pratipadartha, and then anvaya, pratipadartha, then anvayah, then akankshapaतिः. अत्र वाक्य विभागः इत्युक्ते आइडेंटिफाई सब क्लासेस अथवा स्प्लिट इनटू सब क्लासेस अनन्तरं फॉर ईच वाक्य विभागः वी डू दी अन्वय क्रम आकांक्षा इति Akanksha comes to the last one bit or the last, is it? सत्यं प्रति वाक्य विभागम आकांक्षा. So we split the sentences into subclasses. We connect the words with the corresponding subclass. अत्र अस्माकं पुस्तके अपि भवन्तः द्रष्टुं शक्नुवन्ति. कस्मिन् पुटे in page number 169 इत्यस्मिन् पुटे they have एकनिमिषम् अहं दर्शयामि. अत्र this is a different shloka, but you can see here kriya. So the kriya is there. This kriya word is the what I'm saying as vakya vibhagah. We identify each subclass. Corresponding to each subclass, sarvasu vibhaktishu ke shabdaha santi iti vayam pashyamaha. For each subclass, what are the corresponding words in the various vibhaktis iti vayam nirdishamaha. We will identify. Tadanantaram pratyekam subclass nimittam अथवा वाक्य विभागस्य प्रति वाक्य विभागं वयं आकांक्षां कुर्मः. अन्ते तत् सर्वं योजयित्वा अन्वयः जायते. अन्वयः जायते. When you join the akanksha for the individual or the anvayas for the individual subclass, you get the entire anvaya. Ante tu tatparyam, whatever the meaning is. Evam pancha sopanani santi iti chintayantu. Evam kurmah chet paryaptam. So we split sandhi vichedam kurmah. Anantaram prati padasya artham angla bhashayam lekitum shaknuvanti. Angla bhashayam likantu. प्रत्येकं पदस्य अर्थः कः इति. अनन्तरं identify the kriya for each of the subclasses and group the words in the shloka with the subclasses. Idanim samikshya iti asti, avishtah iti asti. So for example, kripaya avishtah, the word kripaya falls under this avishtah subclass, not under samikshya subclass. Evam vayam pratyekam क्रियायाः सम्बद्धाः शब्दाः के इति वयं निर्दिशामः. अनन्तरं प्रति वाक्य विभागं तस्य आकांक्षा पद्धतिं कुर्मः. तत्सर्वं योजयित्वा अन्वयः जायते. अन्ते तात्पर्यम्. एवं तात्पर्यं तु वयम् आङ्ग्लभाषायां लेखितुं शक्नुमः. अत्रापि प्रतिपदार्थः तु आङ्ग्लभाषायां लेखितुं शक्नुमः. अहं वदामि परीक्षार्थम् एवं कुर्वन्तु.
but for our understanding, it will become more and more natural as we keep doing more shlokas. अतः अत्र वयं स्थगयामः, प्रायः समयः बहु अतीतः, क्षम्यताम्। अग्रिमे वर्गे वयम् अनुवर्तयामः। इतोपि केचन श्लोकाः सन्ति प्रथमे अध्याये, तान् अपि वयं समापयामः। अस्तु, अहं मङ्गलश्लोकं वदामि, तदनन्तरं प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओम्। श्री गुरुभ्यो नमः। हरिः ओम्। अस्तु, धन्यवादः सर्वे महोदय। धन्यवादाः। शुभदिनं, शुभरात्रिः। धन्यवादः। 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 अस्तु, समापयामः।